ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्रवेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे तत्र पाणिघः ताडघौ शिल्पिनि इति सूत्रं वयं सर्वादौ पठितवन्तः। विगतपाठे इदं सूत्रम् आरब्धं यत् तत्र पठितं यत् पाणिघशब्दः ताडघ च यः शब्दः वर्तते तत्र हन्तेः टक् टिलोपः घत्वञ्च निपात्यते। पाणिघः ताडघयोः उपपदयोः इति पठितं। पाणिताडयोः उपपदयोः पाणिघः ताडघः इति रूपद्वयं साधितम्। शिल्पार्थः यदि न भवति, शिल्प्यर्थः यदि न भवति तर्हि पाणिघातः ताडघातः इति रूपद्वयं भवति। ततः राजघः उपसङ्ख्यानं कर्तव्यम् इति वार्तिककृता उक्तम्। अतः राजानं हन्ति इति राजघः इति तत्र अस्माभिः साधितम्। ततः आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ क्रियःकरणे ख्युन् इति अग्रिमं सूत्रम् अस्माभिः पठितम्। तत्र येषु च्व्यर्थेषु अच्व्यन्त्येषु कर्मसु उपपदेषु क्रियः ख्युन् स्यात् इति सूत्रस्य अर्थः दृष्टः। अनाढ्यम् आढ्यं कुर्वन्ति अनेन इति आढ्यङ्करणम्। एवमेव अन्यानि अपि उदाहरणानि। असुभगं सुभगं कुर्वन्ति अनेन इति सुभगङ्करणम् इत्यादीनि सर्वाणि अपि उदाहरणानि सूत्रे गृहीतं सर्वमपि शब्दमादाय अस्माभिः अत्र दृष्टानि। ततः आढ्यीकुर्वन्त्यनेन इति प्रत्युदाहरणं दृष्टं। काशिकाकारस्य मतमत्र दृष्टं यत् इह प्रतिषेधसामर्थ्यात् ल्युडपि न इति काशिका। भाष्यमते तु ल्युट् स्यादेव इति चोक्तम्। ततः अच्छौ इति कुतः इति चेत् उत्तरार्थम् इत्युक्तं। तदनन्तरं कर्तरि भुवः खिषुणुचक्षुकयम् इति सूत्रं पठितम्। आढ्यादिषु च्व्यर्थेषु अच्व्यन्तेषु भवतेः एतौ स्तः नाम खिष्णुचक्षुकयौ स्तः इति सूत्रार्थः पठितः। ततः अनाढ्यः आढ्यो भवति इति आढ्यं भविष्णुः आढ्यं भावुकः एवमेव सुभगं भविष्णुः सुभगं भावुकः इत्यादीनि अन्यानि अपि रूपाणि दृष्टानि। ततः स्पृशो नुदके क्विन् इति पूर्वं पठितं सूत्रमत्र स्मारितम्। ततः उक्तं कर्मणि इति निवृत्तं नाम कर्मणि इत्येतस्य अत्र सम्बन्धः न भवति। मन्त्रेण स्पृशति मन्त्रस्पृक् इति भवति इत्युक्तं। नाम कर्मणि इत्येतस्य निवृत्तौ तर्हि यः कोऽपि यत्किमपि उपपदम् अत्र गृहीतुं शक्यन्ते। तत् कर्मोपपदं वा भवतु करणाद्युपपदं वा भवतु। अत एव घृतं स्पृशति इति घृतं स्पृक् इत्यपि उक्तं, मन्त्रेण स्पृशति इति मन्त्रस्पृक् इत्यपि उक्तम्। ततः पूर्वं पठितं शब्दाधिकारे पठितं ऋत्विगदध्रिगस्रगद्दिगुष्णिकञ्चुचिकृञ्चाञ्च इति सूत्रम् अत्र स्मृतं। तत्पूर्वं व्याख्यातमिति उक्तं। पूर्वं युङ् इत्यादीनि उदाहरणानि अस्माभिः दृष्टानि। ततः त्यदादिषु दृशोनालोचने कञ्च इति पूर्वं पठितं सूत्रमत्र स्मृतं।
अस्य उदाहरणानि पूर्वं पठितानि तानि अपि स्मृतानि। प्रकृते तु एतत् सम्बद्धं वार्तिकं पठितमिति कृत्वा इदं सूत्रमत्र उक्तं विशेषेण। वार्तिकं समानान्ययोश्चेति वाच्यम्। एवं खलु त्यदादिषु सत्सु दृशधातोः अनालोचने गम्यमाने कञ् प्रत्ययः भवति, क्विञ्च भवति इत्युच्यते। परन्तु तत्र त्यदादिष्वेव न, तत्र समान इति शब्दः अपि ग्राह्यः, अन्य इति शब्दोऽपि ग्राह्यः। अतः सदृक् सदृशः विकल्पेन सादेशः दृग्दृशवतृषु इत्यनेन, अतः समानदृक् समानदृशः इत्यपि साधितं। ततः अन्यादृक् अन्यादृशः इति रूपद्वयम् इतोपि साधितं। ततः वार्तिकमत्र पठितं क्षोऽपि वाच्यः इति। क्षप्रत्यये सति तादृक्षः सदृक्षः अन्यादृक्षः इत्यादीनि रूपाणि अपि दृष्टानि। ततः सत्सु दुषदृहदुह युजविदभिदच्छिदजनीराजामुपसर्गेऽपि क्विपु इति सूत्रम् अस्माभिः पठितं, पठ्यमानञ्चास्ति। सदादिभ्यः क्विप् स्यात् उपसर्गे सति असति च सुप्युपपदे इति सूत्रस्य अर्थः दृष्टः। सद्धातुसम्बद्धम् उदाहरणद्वयं दृष्टं। द्युसत् उपनिषत्। शून्य अर्थात् सु इति धातुसम्बद्धम् उदाहरणद्वयं दृष्टम्। अण्डसूः प्रसूः इति। ततः द्विषधातुसम्बद्धम् उदाहरणद्वयं दृष्टं। मित्रद्विट् मित्रद्विड् मित्रद्विट् प्रद्विट् इति। तत्र वादृहमुष्णुहृष्णिहाम् इति विकल्पेन घत्वे सति मित्रद्विक् मित्रद्विग् इति अपि रूपद्वयं भवति। एवमेव प्रद्विट् इत्यत्रापि तथैव। तद् अत्र नासीत्, तत्तु मित्रधुक् इत्यत्र आसीत्। मित्रद्विट् इत्यत्र तु द्विविधमेव रूपं, मित्रद्विट् मित्रद्विड् प्रद्विट् प्रद्विड् मित्रधुक् इत्यादौ चत्वारि रूपाणि विकल्पेन घत्वद्वारा वादृहमुः श्णुष्णिहाम् इत्यनेन। ततः प्रधृक् इत्यपि दृहधातुसम्बद्धम् उदाहरणान्तरम् अत्र दृष्टम्। अत्रापि चत्वारि रूपाणि भवन्ति इति गते पाठे उक्तम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अन्यादृगिति आसर्वनाम्नः इत्यात्वं क्षोऽपीति त्यदादिषु समानान्ययोश्च दृशेः क्षोऽपि वाच्येत्यर्थः। सत्सु दुष सद् सु द्विष द्रुह दुह युज विद भिद छिद जिनी राज इति येषां द्वन्द्वात् पञ्चम्यर्थे षष्ठी। अनुपसर्गे इत्यस्य निवृत्त्यैव सिद्धे उपसर्गेऽपि इति वचनम्। अन्यत्र सुब्ग्रहणे उपसर्गग्रहणं नेति ज्ञापनार्थं। तेन वदस्सुपि क्यप्च इति विधिरुपसर्गे इति विधिः उपसर्गे न भवति इति भाष्ये स्पष्टम्। द्युसदिति दिवि सीदति इति विग्रहः। सात्पदाद्योः इति न षत्वं। पूर्वपदात् इति षत्वं तु न भवति। तस्य छान्दसत्वात् आदितेयात् दिविषदः इत्यत्र सुषामादित्वात् षत्वमित्याहुः। उपनिषदिति सदिरप्रतेः इति षत्वम् इति एतावत् पर्यन्तं वयं व्याख्याभागं पठितवन्तः गते पाठे। अयम् अस्मत्क्रमे चतुर्दशः पाठः पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य तत्र पञ्चदशः पाठः अस्माकं क्रमे आरब्धः भवति। अत्र पञ्चदशे पाठे सत्सु दुषदृह इत्यादि सूत्रस्य अवशिष्टानि अन्यानि उदाहरणानि अस्माभिः द्रष्टव्यानि वर्तन्ते। तानि च अग्रे उच्यमानानि सन्ति। मूले पश्यामश्चेत् गोधुक् गोधुक् प्रधुक् इति अस्ति। तत्र
सत्सु दुष द्रुह दुह द्रुह इति धातोः अनन्तरं दुह इति धातुः भवति प्रपूरणार्थकः। तर्हि तत्र गोधुक् इत्यस्य विग्रहः गान्दोग्धि यः सः गोधुक् इत्यत्र द्रष्टव्यः। गो उपपदे सति दुह धातोः सत्सु दुष इत्यादिना क्विप् सर्वलोपः ततः तत्र होढः एतस्य बाधं कृत्वा दादेर्धातोर्घः अयं धातुः दादिः वर्तते घत्वं भवति गोधुग् गोदुग् ततः भष् भावः भवति एकाचो बशो भश्चषन्तस्य स्थोः गोधुग् जलाञ्जषोन्त इत्यनेन घकारस्य गकारः वावसाने इत्यनेन चर्तुं गोधुग् इति रूपद्वयं सिद्धं भवति। गोधुक् गोदुः गोदुहः इत्यादीनि रूपाणि अत्र ज्ञातव्यानि। ततः प्रकर्षेण दोग्धि इति प्रधुक् इति तत्र प्र इति उपसर्गः भवति अन्यानि कार्याणि पूर्वदेव अत्रापि रूपद्वयं प्रधुक् प्रधुग् इति ज्ञातव्यम्। अग्रे सत्सुदुष इत्यादिसूत्रे अग्रिमः धातुः भवति युज् धातुः। तत्सम्बद्धमपि रूपद्वयं दत्तमस्ति मूले अश्वयुक् अश्वयुक् प्रयुक् इति। अश्वं युनक्ति युजसमाधौ युजिरयोगे वा धातुः अत्र स्वीकर्तुं शक्यः। तर्हि अश्व इति कर्मण्युपपदे युज धातोः क्विप् प्रत्ययः प्रकृतसूत्रेण तस्य सर्वलोपः भवति कृदन्तत्वात् प्रातिपदिकत्वं लभ्यते। प्रकृते अश्वयुज् इति लभ्यते तस्य चोः कु इत्यनेन जकारस्य कुत्वेन गकारः लभ्यते तस्य वावसाने इत्यनेन चर्त्वेन अश्वयुक् अश्वयुग् इति रूपद्वयं सिद्धं भवति। अश्वयुजौ अश्वयुजः अश्वयुजम् इत्यादीनि अन्यानि च रूपाणि अत्र सिद्धानि भवन्ति। तदनन्तरं तत्र प्रकर्षेण अथवा प्रकर्षतया युनक्ति इत्येतस्मिन् अर्थे प्रउपसर्गपूर्वकात् युज् धातोः सत्सुदुष इत्यादिना क्विपि सति प्रयुक् इति रूपं सिद्धं भवति। पक्षे प्रयुग् इत्यपि भवति नाम तदेव यथा अश्वयुक् अश्वयुग् इति रूपद्वयं तद्वत् प्रयुक् इत्यत्रापि ज्ञातव्यं। यद्यपि मूले वावसाने इति चर्तुविकल्पः न दर्शितः वर्तते परन्तु अस्माभिः सः विकल्पः स्वयं स्मर्तव्यः। समीचीनम्। अग्रे सत्सुदुषद्रुह इत्यत्र अग्रिमः धातुः भवति विद् इति। तत्र उदाह्रियते वेदवित् निवित् इति उदाहरणद्वयं प्रदीयते। तर्हि वेदं वेत्ति यः सः वेदवित् एवं खलु। तर्हि अत्रापि वेद इति उपपदे सति विद् इति धातोः क्विपि सति वेदवित् वैकल्पिकचर्थद्वारा वेदवित् वेदविद् इति रूपद्वयम् अत्र लभ्यते। निविद् अथवा निवित् निश्शेषेण वेत्ति नि उपसर्गपूर्वक विद् धातोः क्विपि निवित् निविद् निविदौ निविदः इत्यादीनि रूपाणि अत्रापि सिद्ध्यन्ति। ततः व्याख्याता कथयति इत्यादि इति। तत्र अत्रैव उक्तं खलु मूले किं निविदित्यादि नाम इत्यादीनि अपि रूपाणि अत्र ज्ञातव्यानि। तर्हि इत्यादिना अन्ये ये धातवः सूत्रे पठिताः सन्ति भिदादयः तेपि अत्र ग्राह्याः सर्वाणि च रूपाणि वक्तव्यानि। सम्यक्। तत्र व्याख्याता अग्रे रूपं कथयति काष्ठभित् रज्जुच्छित्
भिद् धातोः एकं रूपं कथयति काष्ठभित्। तर्हि काष्ठं भिनत्ति एवमत्र रूपम् अवगन्तव्यम्। क्विपि सति काष्ठोपपदे सति भिद् धातोः काष्ठभित् वैकल्पिकचर्त्वेन काष्ठभित् काष्ठभिदिति रूपद्वयेन लभ्यते। भिदच्छिद छिदिर् धातुः अस्ति अग्रिमः। रज्जुच्छित व्याख्यातरूपम् उदाहरणं कथयनस्ति। रज्जुच्छित रज्जुं छिनत्ति यः सः रज्जुच्छित् तुगागमः द्रष्टव्यः। सम्यक्। अग्रिमः धातुः सूत्रे वर्तते जि जये। तत्र कथयति शत्रुजित् वा न वा। शत्रुं जयते शत्रुं जयति शत्रुजित् शत्रु उपपदे सति जि धातोः क्विपि सति इदं रूपं सिद्धं भवति। ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः न विस्मर्तव्यः। तदेव कथयनस्ति व्याख्यातः ह्रस्वस्य पिति इति तुक् इति। तत्र नी धातोः उदाहरणं व्याख्याता कथयति सेनानीः। सेनां नयति इति सेनानीः। अतः सेना इति उपपदे सति णीयप्रापणे इति धातोः क्विपि सति सेनानी इति भवति। सुप्रत्ययः भवति तस्य सस्य ऋत्वविसर्गे सति सेनानीः इति ईकारान्तपुल्लिङ्गशब्दवत् रूपाणि अत्र भवन्ति। सत्सुदुः नी राजाम् अन्तिमः धातुः अस्ति राजधातुः। राजदीप्तौ दीप्त्यर्थकः धातुः अस्ति खलु। तत्र कथयति विराट्। विशेषेण राजते इति विराट् विसर्गपूर्वक राजधातोः व्रश्च भ्रश्च इत्यादिना षकारस्य डत्वं तस्य विकल्पेन चर्त्वं क्विपः तु सर्वलोपः भवत्येव। विराट् विराड् इति रूपद्वयम् अत्र सिद्धं भवति। अत्र क्विप् तदेव पठ्यमानेन प्रकृतसूत्रेण भवति। समीचीनम्। इदानीं प्रकृते नी इति धातुमादाय कश्चन विशेषः उच्यमानः वर्तते णत्वसम्बद्धः। तदर्थम् अग्रे वार्तिकमत्र पठ्यमानं वर्तते। इदं वार्तिकं व्याख्यायां क्वचित् अस्माभिः पूर्वं पठितं। ग्रामणी इत्यादि शब्दरूपाणां साधनवेलायां तत्र शब्दाधिकारे तत्र अग्रे कथयति अग्रग्रामाभ्यामिति। मूले पश्यामश्चेत् अग्रग्रामाभ्यां नयते ऋणो वाच्यः इत्यस्ति। समीचीनम्। अग्रश्च ग्रामश्च अग्रग्रामौ ताभ्याम् अग्रग्रामाभ्यां नयतेः इति षष्ठ्यन्तं पदं भवति। नी धातोः ष्टिपानिर्देशः कृतः वर्तते। णः इति विधीयमानं प्रथमान्तं वर्तते। अकारः अत्र उच्चारणार्थकः वर्तते। ण इति व्यञ्जनमेव अत्र विवक्षितमस्ति। वाच्यः नाम वक्तव्यः। एवं खलु। व्याख्याता कथयति आत्मनेपदत्वात् अप्राप्ते णत्वे वचनं। क्षन्तव्य आत्मनेपदत्वे इति न असमानपदत्वात् अप्राप्ते णत्वे वचनं। नाम समानपदत्वं प्रकृते नास्ति, असमानपदत्वम् अस्ति। अतः णत्वं प्राप्तं न भवति अट्कुवाङ्नुम् इत्यनेन रसाभ्याम्नो न समानपदे इत्यनेन वा। यतः अट्कुवाङ्नुम् इत्यत्रापि समानपदत्वमेव अपेक्षितं भवति। समीचीनं। तर्हि अग्रनी अग्रे नयति इति अग्रनी नी शब्दात् नाम क्विप् प्रत्ययः भवति। सत्सु इत्यादिना समासः भवति। अग्रनी पूर्वस्मिन् पदे अत्र निमित्तं भवति रेफः अग्र इति। अतः उत्तरपदे विद्यमानस्य नी इत्यत्र नकारस्य णत्वं भवति। अग्रणी विभक्तिकार्ये कृते अग्रणीः इति रूपं सिद्धं भवति। एवमेव ग्रामं नयति इति
ग्रामणीः इति तत्र ग्राम इति उपपदे नि इति शब्दस्य यः नकारः तस्य नकारस्य अणत्वं भवति विभक्तिकार्ये कृते ग्रामणीः इति रूपम् अत्र सिद्धं भवति। समीचीनम् इति अयम् एतावान् विशेषः सत्सुदुष इति सूत्रे अग्रग्रामाभ्यान्नेते रणोवाच्यः इति वार्तिके च भवति। एवञ्च क्रमशः अस्माभिः सर्वाणि अपि उदाहरणानि अत्र सुष्ठुतया दृष्टानि। अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते भजोण्विः इति। भजः इति पञ्चम्यन्तं भवति, ण्विः इति प्रथमान्तं भवति। सुपिस्थः इत्यतः सुपि यतः कर्मणि इति निवृत्तम् इति पूर्वमेव उक्तं। ततश्च सत्सु दुषदृहदुह युजविदभिदच्छिदजनीराजामुपसर्गेऽपि कुपित्यतः उपसर्गे अपि इति अनुवर्तते। धातोः प्रत्ययः परश्च एते अन्ये च अधिकाराः अत्र लभ्यन्ते। तत्र मूले सूत्रार्थः दृष्टः। सुप्युपसर्गे चोपपदे भजेर्णुः स्यात्। व्याख्याता अपि कथयति सुपि उपसर्गे चोपपदे भजेर्णुरित्यर्थः। अत्र सुबन्तम् उपपदं कीदृशमपि भवितुमर्हति। कर्म वा करणं वा, कर्मण्युपपदभूत एव अपेक्षितः इति नास्ति। अंशभाक् प्रभाक् इति रूपद्वयं साधितम्। अत्र भज धातुः भवति अंशं भजते भजसेवायाम्। अंशं भजते इति विग्रहे अंश इति उपपदे सति कर्मण्युपपदे सति भज धातोः णुप्रत्ययः भवति। णेः सर्वलोपः भवति किब्बुवदेव। णित्करणं तु प्रकृते अतोपदः याः इत्यनेन उपदः वृद्धिर्भवतु तदर्थम्। अतः अंशभाज इति चोः कु इत्यनेन कुत्वं वावसाने इत्यनेन विकल्पेन चर्त्वे अंशभाक् अंशभाग् अंशभाक् अंशभाग् इति रूपद्वयम् अत्र भवति। ततः प्रभाक् इति च अग्रे वर्तते। इति उपसर्गः वर्तते, प्रकर्षेण भजते, प्रभाक् इति च भवति। व्याख्याता कथयति णित्वात् उपदः वृद्धिः। स च विषयः स्पष्टः एव इति एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति मूले व्याख्यायाञ्च अदोनन्ने इति। अदः इति पञ्चमी विभक्तेः एकवचनं भवति। अनन्ने इति सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। इदं भजोणिः इति सूत्र समनन्तरमेव अस्ति इति नास्ति। तत्र अष्टाध्याय्याः सूत्रक्रमं पश्यामश्चेत् भजोणिः छन्दसि सहः वहश्च कव्यपुरीशपुरीष्येषु ञुट् हव्येनन्तः पादं जनसनखनक्रमगमो विट् तदनन्तरमस्ति अदोनन्ने इति। अतः विटः विषयः अत्र भवति। अस्तु, परन्तु न अन्नम् अनन्नं तस्मिन् अनन्ने इति विग्रहः अत्र द्रष्टव्यः। व्याख्याता कथयति विट् स्यादिति शेषपूर्णमिदं मूले तथा उक्तमस्ति खलु। विट् स्यात् तावदेव।
कः अर्थः कः? अन्नशब्दभिन्ने सुप्युपपदे उपपदम् अन्न इति नापेक्षितं। कथयति अदेर्विट् स्यात् इति फलितम्। कथयति जनसनखनक्रमगमो विट् इति छान्दस्सूत्रात् विडित्यनुवर्तते खलु इत्यस्ति। अत एव नाम भजोणिः एतदनन्तरं छन्दसि सह वहश्च नाम छन्दसि सहः इत्यतः छन्दसि इत्येतस्य अनुवर्तनं वहश्च कव्यपुरीषपुरेशेषु ण्युट हव्यनन्तः पादं जनसनखनक्रमगमो विट् एतावत् पर्यन्तं वेदस्य विषयः भवति। अतः तानीमानि सूत्राणि अत्र नोक्तानि वैदिकप्रकरणे एव एतानि व्याख्यास्यन्ते। सम्यक् तत् नाम तस्मात् अत्र विट् इति अनुवर्तते कथयति। तर्हि उदाह्रियते आमम्मत्ति आमात् आमस्य भक्षणं यः करोति। आम अर्थात् धान्यम् अपक्वं धान्यम् एवं खलु। अथवा अपक्वं किमपि खाद्यं तद् आम इत्युच्यते। अतः आमम् अत्तिति आमात् आम इति उपपदे सति अदभक्षणे इति धातोः णुणि प्रत्ययः भवति। क्षन्तव्यः विट् प्रत्ययः णेः प्रसङ्गः नास्ति विट् प्रत्ययः भवति। विटः सर्वलोपः भवति वेरप्रक्तस्य इत्यादिकम्। आम अद् सवर्णदीर्घः आमाद् विकल्पेन चत्वेन आमात् आमादिः रूपद्वयं लब्धं भवति। अग्रे कथयति व्याख्याता सस्यादिति मूले अस्ति खलु सस्यात् सस्यम् अत्तीति विग्रहः व्याख्याता कथयति। अतः सस्य इति उपपदे अदधातोः क्विपि सस्यात् सस्याद् इति रूपद्वयम् अत्र सिद्धं भवति। समीचीनं। ततः अनन्ये किम् अन्नादः प्रत्युदाहरणं दीयते। अन्नम् अत्ति इति अत्र तु विट् न भवति कर्मण्यणेव भवति। अतः व्याख्याता कथयति कर्मण्यण् अन्नादः। तर्हि वयम् अन्नादाः स्मः अन्नादः न स्मः। अर्थात् तत्र अन्नाद् इति तकारान्तं दकारान्तं प्रातिपदिकं न भवत्येव इति भावः। आम् वयं फलादः भवितुम् अर्हमः अथवा मानवः फलात् भवति। पञ्चमी एकवचनमपि भवति परन्तु अर्थान्तरमपि तत्र भवति फलमत्ति इति फलात् एवं खलु। मानवः गोधूमात् अपि भवति। अतः क्वचित् काव्यकरणवेलायां विशिष्टाः प्रयोगाः अत्र कर्तुं शक्यन्ते। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अग्रिमं सूत्रं पठामः। क्रव्ये च इत्यस्ति। क्रव्ये इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। च च इति अव्ययपदं भवति। प्रकृते सुपिस्थः इत्यतः सुपि जनसनक्रमगमो विट् इत्यतः विट् अदोनन्य इत्यतः अधः धातोः प्रत्ययः परश्च इति च अनुवर्तते। एवं खलु। अग्रे उच्यते मूले अदेर्विट्। व्याख्याता कथयति अदेर्विडिति शेषपूर्णमिदं नाम क्रव्ये उपपदे अद धातोः विट् प्रत्ययः भवति इति सूत्रस्य अर्थः।
कथयति पूर्वेण सिद्धे वचनम् अण्बाधनार्थं कथयति अण्बाधनार्थमिति क्रव्ये अदेर्विडेव न तु अण् इत्यर्थात् अण् इत्यर्थलाभात् इति भावः इति। एवं खलु वस्तुतः अणः प्राप्तिः भवति वा इति चिन्तनीयमत्र। यतः क्रव्य इति क्रव्यं नाम अपक्वं मांसं। क्रव्य इत्यस्य क्रव्य इति उपपदे सति अदधातोः विडेव खलु भवति अदोनन्ये इत्यनेन। तथापि इदं सूत्रं यदा आरभ्यते तत्र उच्यते अणबाधनार्थम् इति उच्यमानं वर्तते। एवं खलु तस्य अग्रिमविवेचनेन स्पष्टता भविष्यति। अस्तु क्रव्यम् अतीति क्रव्यात् इति तु सिद्धं। तत्र मूले च कथयति क्रव्यात् आममांसभक्षकः। आमः नाम आमं नाम अपक्वं किं मांसं तस्य भक्षणं यः करोति। अतः सः क्रव्यात् अथवा क्रव्याद् भवति। पूर्वेण सिद्धे वचनम् अणबाधनार्थं नाम अणः बाधनाय। अस्तु अत्र विचारः इतोपि कर्तव्यः अस्ति, अग्रे पठित्वा आगच्छामः। कथं तर्हि इति मूले पश्यन्तु। कथं तर्हि क्रव्यादो अस्रपः आशरः इति कथयति क्रव्ये उपपदे विड् एव इति नियमात् अणः असम्भवादित्याक्षेपः। क्व क्रव्यादः इति अत्र अण् अस्ति। प्रथमाविभक्तेः एकवचनमिदम् अस्ति क्रव्यादः। समाधत्ते पक्वमांस इति मूले पक्वमांसशब्दे उपपदे अण् खलु। नाम पक्वमांसं यदि वर्तते तदा तु उपपदे तादृशपक्वमांस उपपदे अण् एव भवति इति भावः। अतः क्रव्यादः इति सिद्ध्यति। प्रथमाविभक्तेः एकवचने अकारान्तशब्दः अयं सिद्ध्यति इति भावः। कथयति तर्हि पक्वमांसाद् इति स्यात्। तर्हि क्रव्यादः इति कथम् उदाह्रियते? पक्वमांसादः इति उदाहरणीयं खलु। यतः क्रव्यस्य क्रव्यात् इत्येतस्य अर्थः अधुनैव खलु कृतः आममांसभक्षकः इति। एवं खलु कथयति इत्यतः आह उपपदस्य क्रव्यादेश इति। कथयति उपपदस्य क्रव्यादेशः प्रशोदरादित्वात्। कुत इत्यतः प्रशोदरादित्वात् इति। एवं खलु नाम प्रकृते पक्वमांस इति उपपदं भवति। तस्य उपपदस्य स्थाने क्रव्य इति आदेशः क्रियते। सम्यक्। अतः स च आदेशः प्रशोदरादित्वात् तत्र भवति। सम्यक्। अतः वस्तुतः पक्वमांसे शब्दे उपपदे अण् प्रत्ययः भवतु तदर्थम् इदं सूत्रम्। अपक्वमांसे उपपदे तु अण् न भवतु तत्र विडेव भवतु तदर्थञ्च इदं सूत्रम् इति कृत्वा अस्य सूत्रस्य आरम्भस्य प्रयोजनं भवति। अतः विशेषः अस्ति। प्रथमविभक्तेः एकवचने क्रव्यात् इति रूपं चेत् तर्हि अपक्वस्य मांसस्य भक्षकः इति अर्थः। यदि क्रव्यादः इति अकारान्तः प्रथमाविभक्तेः एकवचने श्रूयते तर्हि पक्वस्य मांसस्य भक्षकः। परन्तु तत्र पक्वमांस इति उपपदं यत् तस्य स्थाने क्रव्य इति आदेशः प्रशोदरादित्वात् निपात्यते। अतः क्रव्यादः क्रव्याद् इति अकारान्तत्वहलन्तत्वभेदकारणात् अर्थभेदो भवति। समीचीनम् इति एतत् सूत्रगतः अयं कश्चन विशेषः भवति।
इदानीम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। दुहः कब्घश्च इत्यस्ति। तत्र दुहः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। कपु इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति च अव्ययपदं भवति। प्रकृते सुपिस्थः इत्यतः सुपि धातोः प्रत्ययः परश्चैते च अधिकाराः लभ्यन्ते। सूत्रार्थः उच्यते। सुप्युपपदे दुहः कप् स्यात्। प्रकृतेः घश्चान्तादेशः इत्यर्थः। सम्यक्। नाम प्रकृतिः का दुह्, तस्याः हकारस्य घकारादेशः भवति इति भावः। सम्यक्। तत्र उदाह्रियते कामदुघा इति। व्याख्याता कथयति धेनुरिति शेषः। कामम् अपेक्षितं दुग्धे इति विग्रहः। दुग्धे इति आत्मनेपदे प्रथमाविभक्तेः एकवचने क्रियापदं भवति। दुः प्रपूर्ण इति धातोः। तर्हि काम इति उपपदे सति दुः धातोः प्रकृतसूत्रेण कप् इति प्रत्ययः। दुः कप् घश्च इत्युक्तं खलु। अतः कपः तत्र अ अवशिष्यते, सः पित् कित् च। काम दुः अ। कपः कित्वात् लघुपदगुणः न भवति। अतः काम दुः अ, अपि च हकारस्य घकारोऽपि कामदुघ अ, कामदुघ। ततः अदन्तलक्षणे टापि विभक्तिकार्ये च कृते कामदुघा इति रूपं सिद्धं भवति। एवमेव उपसर्गरूपम् उपपदमपि भवितुमर्हति। सुष्ठुतया दुग्धे इति सुदुघा इत्यपि प्रयोगः दृश्यते। अस्तु, परन्तु अत्र तु सुदुघा इति नास्ति, अत्र तु कामदुघा इत्येव अस्ति। समीचीनम्। ततः अग्रे सूत्रम् अस्ति। अन्येभ्योऽपि दृश्यन्ते। मूले व्याख्यायाञ्च दुः कब्घश्च एतदनन्तरं मन्त्रे श्वेतवहोक्तशस् पुरोडाशोणुन् इति सूत्रं त्यक्तवान्। यतः छान्दसं तत् अवेयजः इत्यपि त्यक्तवान्। विजुवे छन्दसि इत्यपि त्यक्तवान्। आतो मनिन् क्वनिप् वनिपश्च इत्यपि त्यक्तवान्। ततः अन्येभ्यो दृश्यते इति कथयन्नस्ति। सम्यक्। अग्रे आदौ सूत्रस्य अर्थं पश्यामः। अन्येभ्यः इति पञ्चम्यन्तं भवति। अपि इति अव्ययं भवति। दृश्यन्ते इति क्रियापदं भवति। ततः विजुपे छन्दसि व्याख्याता किं कथयन्नस्ति पश्यन्तु। विजुपे छन्दसि आतो मनेन् क्वनि वनिपश्च इत्यधिकारे इदं सूत्रम्। एतत् अधिकारद्वयमस्ति, तदधिकारे इदं सूत्रं पठ्यते। अपि च अत्र धातोः प्रत्ययः परश्च, एते अपि अधिकाराः सम्बध्यन्ते। छन्दसि इति निवृत्तं। व्याख्याता कथयति निवृत्तमिति व्याख्यानादिति भावः। किं निवृत्तं? छन्दसि इति निवृत्तं। नाम विजुपे छन्दसि इत्यतः छन्दसि इत्येतस्य अत्र सम्बन्धः न भवति व्याख्यानात्। कथयति तत्र मूले उक्तवान् खलु मनिन् क्वनिप् वनिप् विच् एते प्रत्ययाः धातोः स्युः इत्युच्यते।
अन्येभ्यो दृश्यन्ते इत्येतस्य अयम् अर्थः लभ्यते। नाम मनिन् क्वनिप् वनिप् विच् एते प्रत्ययाः धातोः नाम अन्येभ्यः धातुभ्यः अपि दृश्यन्ते विहिताः इति भावः। कथयति अग्रे व्याख्यातारं पश्यामः। मनिनि अन्यः नकारः इत् नाम प्रथमः यः नकारः सः न, अपरः नकारः इत् संज्ञकः भवति। अथवा उभयोः कश्चन एकः इति संज्ञकः क्रियते चेत् एकः नकारः तु कथञ्चित् अवशिष्यते एव इति भावः। परन्तु अन्त्यस्य एव कुर्मः। इकारः उच्चारणार्थः एवं खलु। किमवशिष्यते? मनिन् इत्येतस्य मन् एतावदेव अवशिष्यते। अग्रे कथयति क्वनिपि विनिपि च पकारः इत् इकारः उच्चारणार्थः। तर्हि क्वनिपः किम् अवशिष्यते? वन् इति अवशिष्यते। वनिपः किम् अवशिष्यते? अस्यापि वन् इत्येव अवशिष्यते। सम्यक्। सुशर्मा प्रातरित्वा इत्यादीनि लक्ष्याणि साधनीयानि वर्तन्ते, अर्थात् इत्यादीनि उदाहरणानि साधनीयानि वर्तन्ते। परन्तु ततः अपि पूर्वम् अत्र अन्यत् सूत्रमेकं पठनीयं वर्तते, इणनिषेधविधायकं साप्तमिकं सूत्रम्। मूले व्याख्यायाञ्च सूत्रं दृश्यते नेड् वशीकृति इति। तत्र न इति अव्ययपदं भवति। इट् इति प्रथमाविभक्तेः एकवचनान्तं भवति। वशी इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। कृति इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। कथयति षष्ठ्यर्थे सप्तम्यौ नाम वशी इति कृति इति उभयत्रापि षष्ठ्यर्थे सप्तमी वर्तते इति। वशा कृद् विशेष्यते। वश यः वर्तते तेन कृद् विशेष्यते। तदादिविधिः तदाह वशादेरिधिः। वशादेः कृतः नाम वशप्रत्याहारस्थः यः वर्णः सः आदिः भवति। यस्य कृतः वशादेः कृतः इण् न स्यात्, तस्य कृतः तत्र इडागमः न भवति। केनचन सूत्रेण प्राप्तः इडागमः न भवति इति भावः। समीचीनम्। उदाहरणं पश्यामः। सुशर्मा ततः अपि पूर्वमूले किमुक्तं? श्रृ इत्यस्ति। सुष्ठुष्णाति हिनस्ति पापानि यः सः सुशर्मा इति अर्थः अत्र ग्राह्यः। अन्येभ्यो दृश्यन्ते इति सूत्रद्वारा अत्र मनिन् प्रत्ययः भवति। सु उपपदे सु श्रृ मन् तदेव व्याख्याता कथयति श्रृ धातोर्मनिन्। धातोः गुणः भवति शर् मन् शर्मन्। इदानीं शर् श्रृ मन् इत्यवस्थायां प्रकृते आर्धधातुकस्य एडवलादेः इत्यनेन इडागमः प्राप्तः आसीत्। तस्य नेड् वशीकृति इत्यनेन निषेधः भवति। अन्यथा सुशरिमन् इति किमपि अनिष्टं रूपं भवति स्म। अतः सुशर्मन् इति रूपं सिद्धं भवति। राजा राजानौ राजानः इति वत् शर्मा शर्माणौ शर्माणः इत्यादीनि रूपाणि द्रष्टव्यानि। तानि तु शब्दाधिकारप्रकरणे सविस्तरम् अस्माभिः साधितानि। इति मन् प्रत्ययस्य उदाहरणम्। इदानीं क्वनिपः उदाहरणम् अग्रे उच्यमानं वर्तते। प्रातरित्वा इति अस्ति। व्याख्याता कथयति इणधातोः क्वनिप् इति।
प्रातर् उपपदे सति इणगतौ इति धातोः क्वनिप् केन अन्येभ्यो दृश्यन्ते इत्यनेन क्वनिपः वन् अवशिष्यते। प्रातःकाले एति गच्छति यः सः प्रातरित्वा भवति। समीचीनम्। अतः प्रातर् इति उपपदे इन् धातोः क्वनिप् क्वनिपः वन् अवशिष्यते। अयं कित् अस्ति, अतः गुणः न भवति। प्रातर् इ वन्। समीचीनम्। ह्रस्वस्य पिति कृति तु कित्तेन तुगागमः भवति। प्रातर् इत् वन्, प्रातरित्वन् इति रूपम् अत्र सिद्धं भवति। नाम मूलशब्दः अत्र सिद्धः एवं रीत्या भवति। प्रातरित्वन् एतस्य विभक्तिकार्ये कृते प्रातरित्वा, प्रातरित्वानो, प्रातरित्वानः इत्यादीनि रूपाणि भवन्ति इति मनिनः क्वनिपः च एकम् उदाहरणम् अस्माभिः दृष्टम्। वनिपः विचः वा उदाहरणम् अन्येभ्यः धातुभ्यः सद्यः न चर्च्यमानः अस्ति, अग्रे कदाचित् चर्च्येत। इदानीं अग्रे सूत्रं पठ्यमानं वर्तते आत्वविधायकम्। प्रायः विन् प्रत्ययान्तमपि उदाहरणम् इदानीम् अग्रे उच्यमानं वर्तते। विन् इति न, वनिप् इति क्रमशः कथयन् अस्ति। क्वनिपः सुशर्मा, मनिनः सुशर्मा, क्वनिपः प्रातरित्वा। इदानीम् अवावा इति वनिपः उदाहरणं द्रष्टव्यं वर्तते। सम्यक्। तत्र अव उपसर्गपूर्वकात् इण धातोः वन् प्रत्ययः क्रियते। पश्यामः। इण ओण्ड् इति धातुः। कः धातुः? ओण्ड् धातुः। अयं धातुः पूर्वमस्माभिः सुष्ठुतया पठितः वर्तते। ततः अपि पूर्वम् अवावा इत्यतः अपि पूर्वं विजावा इति अस्ति वस्तुतः। तत्र तु जन् धातुः भवति। अस्तु क्रमशः गच्छामः, सूत्रमादौ पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। विड्वनोरनुनासिकस्यात्। मम पुस्तके मूले व इति लुप्तः वर्तते, विड्नो इति जातमस्ति, अतः तत्र विड्वनो इति कुर्मः। एवं खलु? विड्नो इति नास्ति, विड्वनोरनुनासिकस्यात् इत्यस्ति। षष्ठमिदं सूत्रं भवति आत्वप्रकरणस्थं। सूत्रे विड्वनोः इति सप्तमी विभक्तेः द्विवचनान्तं प्रथमं पदं भवति। ततः अनुनासिकस्य षष्ठ्यन्तं पदं भवति। आत् इति तु प्रथमान्तं पदं भवति। विट् च वन् च विड्वनौ, तयोः विड्वनोः इतरेतरयोगद्वन्द्वः भवति। आत् इत्यत्र तपरकरणं भवति। समीचीनम्। अङ्गस्य इत्यधिकारे इदं सूत्रं पठितं भवति। व्याख्याता कथयति विड्वनोरिति सप्तमी अनुनासिकस्य आदिच्छेदः विजावा इति सूत्रार्थः द्रष्टव्यः आदौ मूले। अनुनासिकस्य आत् स्यात्। कदा? यदा विट् प्रत्ययः वन् वा प्रत्ययः परतः भवति तदा अनुनासिकान्तस्य अङ्गस्य आदादेशः भवति। तर्हि जनावेति, जनेर्वनिप्। सम्यक्। वनिप् प्रत्ययः भवति, येन अन्येभ्यो दृश्यन्ते खलु। वि उपसर्गपूर्वकतया। वि
तदेव विजायते इति विजावा, वि जन् वनिप्, वनिपः वन् अवशिष्यते, वि जन् वन्, विड्वनोरनुनासिकः स्यात्, नाम वनिपरतः अत्र इदानीं विड्वनोरनुनासिकः स्यात् इत्यनेन आत्वं, वि ज आ वन् सवर्णदीर्घः, विजावन् विजावन् इति रूपं सिद्धं भवति इति मूलशब्दः सिद्धः भवति। व्याख्याता कथयति जनेर्नकारस्य आकारः सवर्णदीर्घः, तर्हि विजावन् इति राजन्वत् विजावा विजावौ विजावानः इत्यादीनि रूपाणि अत्र भवन्ति। समीचीनं। विजायते इति विजावा। उदाहरणान्तरं कथयति अग्रे, ओण्ऋ अवावा, व्याख्याता कथयति ओणेर्वनिप् अन्येभ्यो दृश्यन्ते इत्यनेन तस्य वन् इति अवशिष्यते। समीचीनम्। ओण् वन् कथयति अणकारस्य आकारः अवादे, अणकारस्य आकारः ओ आ वन्, अवादेशः कस्य ओकारस्य, अव आ वन् अवावन् इति मूलशब्दः सिद्ध्यति। एवं खलु। अतः अवावा इति रूपं सिद्धं भवति विभक्तिकार्ये कृते। अन्यानि रूपाणि अवावा अवान्, अवावा अवावानौ अवावानः इत्यादीनि अत्र द्रष्टव्यानि। समीचीनम्। अग्रे विच् मूले अस्ति खलु, विच् व्याख्याता उदाह्रियते इति शेषः, नाम विच् प्रत्ययस्य उदाहरणम् उपस्थाप्यते, उदाह्रियते। रोट् रेट् व्याख्याता ऋषहिंसायां विच् केन अन्येभ्यो दृश्यते, वेरप्रक्तस्य इति बलोपः, नाम सर्वलोपः भवति। अतः लघुपदगुणः भवति उभयत्रापि, उभयत्रापि षकारस्य जष्ट्वेन डत्वं भवति, विकल्पचर्त्वेन रोट् रेट् अथवा रोड् रेड् इत्यादीनि रूपाणि अत्र लभ्यन्ते। हिंसार्थकं धातुद्वयं भवति, नाम यः हिंसां करोति सः रोट् अथवा रेट् भवति इति भावः। सम्यक्। अग्रे कथयति सुगण, कथयति गणेर्विच् केन अन्येभ्योऽपि दृश्यन्ते इत्यनेन एव। अतः विचि सति शोभनतया गणयति यः सः सुगण इति भवति। अयं स्वार्थण्यन्तः धातुः अणेर्णिटि, नाम विचि सति अणेर्णिटि इत्यनेन अणेर्लुक् भवति, विचः अपि सर्वलोपः भवति, सुगण इत्येव अवशिष्यते। सुगण सुगणौ सुगणः इत्यादीनि रूपाणि शब्दाधिकारे सुष्ठु अस्माभिः साधितानि। सम्यक्। इति एतावान् विशेषः अन्येभ्योऽपि दृश्यते इत्यत्र दृष्टः अथवा इत्यत्र भवति, नेड्वशीकृति विड्वनोरनुनासिकः स्यात् इत्यत्र च भवति। इदानीं क्विप् प्रत्ययविधायकं सूत्रान्तरं पठनीयम् अस्ति अस्माभिः। सत्सु दुषतुः इत्यादिकमेकं सूत्रं पठितम्। अधुना तस्मिन्नेव पादे कानिचन सूत्राणि अग्रे गत्वा, केभ्यश्चित् सूत्रेभ्यः अनन्तरं गत्वा इदं सूत्रं लभ्यते यदग्रे पठ्यमानं वर्तते, मूले व्याख्यायाञ्च क्विप् च इति। क्विप् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। च इति तु अव्ययपदं भवति। तत्र अयमपि इत्युक्तं खलु, मूले पश्यन्तु, नाम धातोः प्रत्ययः परश्च इति सर्वं लभ्यते। अयमपि दृश्यते कथयति सर्वधातुभ्यः सोपपदेभ्यः निरुपपदेभ्यश्च छन्दसि लोके च क्विप् दृश्यते इत्यर्थः। सर्वत्र दृश्यते। सोपपदभूतः भवतु धातुः, निरुपपदो वा भवतु, कीदृशो वा भवतु, अयं क्विप् कर्तृर्थे लोके वा वेदे वा सर्वत्र दृश्यते इति भावः।
एवं खलु कथयति नन्वनेनैव सिद्धे सत्सु दुषिति सूत्रे व्यर्थम् इत्यतः सत्सु दुषे इति मूलमिति सत्सु दुष इति त्वस्यैव प्रपञ्चः नाम सत्सु दुष इति सूत्रम् अस्यैव प्रपञ्चभूतं भवति इति भावः कस्य क्विप्च इत्येतस्य एवं खलु कथयति सत्सु व्याख्यातः सत्सु दुष इति सूत्रं तु क्विप्च इत्यस्यैव प्रपञ्चत्यर्थः अस्तु इति उक्तमेव उदाह्रियते पूर्वम् उदाहृतं वर्तते इदं परन्तु अत्र पुनः प्रकरणविशेषरूपेण उदाह्रियते तत्र उखास्रत् इति मूले दृश्यते खलु व्याख्यातः उखास्रदिति किं कथयति उखायाः स्रंसते स्रंसु अवस्रंसने इति खलु अतः उखा इति उपपदे सति स्रंस नाम एकप्रकारेण श्रवणं पतनं वा उखा इति उपपदे पञ्चम्यन्ते उपपदे सति स्रंस इति धातोः क्विप् चैतन्येन क्विप् तदेव कथयति स्रंसेः क्विपकेन क्विप् चैतन्येन अनिदितां हल उपधायाः क्ङीति इत्यनेन सूत्रेण न लोपः इति कथयति व्याख्याता वसुस्रंसु ध्वंस्वनुडुहान् दः इत्यनेन सूत्रेण सकारस्य दकारः भवति अतः उखास्रद् वैकल्पिकचर्त्वेन उखास्रत् उखास्रद् इत्यादीनि रूपाणि लभ्यन्ते एवं खलु तत्र वसु प्रत्ययान्तस्य सकारान्तस्य स्रंसु ध्वंसु इत्यनयोः अनुडुः शब्दस्य पदान्ते दकारादेशः भवति इत्युच्यते खलु पदान्तत्वमपेक्षितम् अतः प्रकृते सर्वापि योग्यता अस्ति उखास्रत् उखास्रंसौ उखास्रंसः इत्यादीनि रूपाणि अत्र द्रष्टव्यानि समीचीनं ततः नलोपः द्वित्वे बहुत्वेपि भविष्यति उखास्रसौ उखास्रसः इत्यादीनि रूपाणि द्रष्टव्यानि अस्तु अग्रे उदाह्रियते पर्णध्वत् इत्यस्ति पर्णाध्वंसते इति विग्रहः कथयति उखायाः स्रंसते इति पूर्वं विग्रहः उक्तः अत्र पर्णाध्वंसते खलु ध्वंसु अवस्रंसने एव अर्थे धातुः भवति अत्रापि पर्ण उपपदे ध्वंसधातोः क्विपि कुतः सर्वलोपः अन्यसां हलोपधायाः क्ङित्यनेन न लोपः पर्णध्वस् वंसु स्रंसु ध्वंसनुडुहान्तः इत्यनेन दकारादेशः पर्णध्वत् पर्णध्वद् इति रूपद्वयं विकल्पचर्त्वेन लभ्यते समीचीनं ततः वाहभ्रट् इति वाहात् भ्रश्यति इति विग्रहः वाहः नाम अश्वः भ्रंशु अवस्रंसनार्थक एव सोऽपि धातुः अतः वाह इति उपपदे सति भ्रंशधातोः क्विप् नलोपः एवं खलु व्रश्च सृजमिति व्याख्यातः कथयति व्रश्चादिनाशः षत्वं भवति वाह भ्रश् तस्य पदान्तत्वात् जष्ट्वं वाह भ्रड् विकल्पचर्त्वद्वारा वाहभ्रट् वाहभ्रड् इति रूपद्वयम् अत्र लभ्यते समीचीनम् इति एवमेव अन्यानपि धातून् सोपसर्गान् सोपसर्गान् निरुपसर्गान् वा गृहीत्वा क्विपि सति अस्माभिः कर्तृर्थे क्विपि सति अस्माभिः रूपाणि निर्मातुं शक्यन्ते अत्र तु कतिचन एव रूपाणि उक्तानि अन्यानि अपि उदाहरणानि अत्र सम्भवन्ति अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः 15 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।